ओंकारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामिदं मोक्षदं चैव ओंकाराय नमो नमः। ओंकाराय नमो नमः। ओंकाराय नमो नमः। श्री द्वितीये सर्गः सागरमनादृश्यमतिक्रम्य महाबलः त्रिकूटस्य तटे लङ्कां स्थितः स्वस्थो ददर्शः। ततः पादपमुक्तेन पुष्पवर्षेण वीर्यवान् अभिवृष्टस्ततस्तत्र बभौ पुष्पमयो हरि योजनानां शतं श्रीमास्तीर्त्वामप्युत्तमविक्रमा अनिश्वसन् कपिस्तत्र न गलानिमधिगच्छति। शतान्याहं योजनानां क्रमेयं सुबहुन्यपि किं पुनः सागरस्यान्तं सङ्ख्यातं शतयोजनं। सा तु वीर्यवतां श्रेष्ठा प्लवतामपि चोत्तमा जगामा वेगवान् लङ्कां लङ्कयित्वा महोदधिम्। शाद्वलानि च नीलानि गन्धवन्ति वनानि च मधुमन्ती च मध्येन जगामा नगवन्ती च। शैलाश्च तरुसञ्छन्ना वनराजीश्च पुष्पिता अभिचक्राम तेजस्वी हनुमान् प्लवगर्षभः। सा तस्मिन् चले तिष्ठन् वनान्युपवनानि च साननाग्रे स्थितां लङ्कां ददर्श पवनात्मजा। सरलान् कर्णिकाराश्च खजूरांश्च सुपुष्पितान् प्रियालान् मुचुलिन्दांश्च कुटजान् केतकानपि प्रियङ्गून् गन्धपूर्णाश्च नीपान् सप्तछन्दंस्तथा अस्नानान् कविदाराश्च करवीराश्च पुष्पितान् पुष्पभारनिबन्धाश्च तथा मुकुलितानपि पादपान् विहगाकिरणान् पवनाधूतमस्तकान् हंसकारण्डवाकीर्णा वापि पद्मोत्पलावृता आकीर्णान् विधीन्तरम्यान् विविधाश्च जलाशयान्। सन्ततान् विविधैः वृक्षैः सर्वतोफलपुष्पितैः उद्यानानि च रम्याणि ददर्श कपिकुञ्जरा। समासाद्या च लक्ष्मीन् वा लङ्कां रावणपालितां परिखाभिः सपद्माभिः सोत्पलाभिरलङ्कृतां सीतापहरणात् तेन रावणेन सुरक्षितां। समन्ताद्विचरद्भिश्च राक्षसैरुग्रधन्वभिः काञ्चनेनावृतं रम्यां प्राकारेण महापुरीं गृहैश्च गिरिसङ्कासैः शारदाम्बुदसन्निभैः पाण्डुराभिः प्रतोलिभिरुच्चाभिर्संवृताम् अट्टालकशताकीर्णा पताकाध्वजशोभितां तोरणैः काञ्चनैः दिव्यैः लतापङ्क्तिविराजितैः ददर्श हनुमन् लङ्कां देवो देवपुरीमिव। गिरिमूर्ध्नि स्थितां लङ्कां पाण्डुरैः भवनैः शुभैः ददर्श सा कपिः श्रीमान् पुरीमा आकाशगामिव। पालितां राक्षसेन्द्रेण निर्मितां विश्वकर्मणा
प्लवमानमिवाकाशे ददर्श हनुमान् कपिं वप्रप्रकार जगनां विपुलाम्बुवनाम्बरां शतग्निशूलकेशान्तामट्टालकवतंसकां मनसेव कृतं लङ्कां निर्मितां विश्वकर्मणाम्। द्वारमुत्तारमासाद्या चिन्त्यामास वानरा कैलासनिलयप्रख्यामामलिखामिवाम्बरं ध्रियमाणमिवाकाशमुच्यतैः बहुनोत्तमैः सम्पूर्णां राक्षसैः घोरैः नागैः भोगवतीमिव अचिन्त्यां सुकृतां स्पृष्टां कुबेराद्युमिषतां पुरा द्रष्टाभि बहुभिः शूरैः शूलपट्टिसपाणिभिः रक्षितां राक्षसैः घोरैः गुहमासीसविषेरिव तस्याश्च महतीं गुप्तिं सागरं च निरीक्ष्य सा रावणं च रिपुं घोरं चिन्तयामास वानरा आगत्यापि हर्यो भविष्यन्ति निरर्थिकाः न हि युद्धेन वै लङ्का शक्या जेतुं सुरेरपि इमां त्वविषमां लङ्कां दुर्गां रावणपालितां प्राप्यापि सुमहाबाहो किं करिष्यति राघव। अवकाशो न साम्रस्तु राक्षसेष्वधिगम्यते न दानस्य न भेदस्य नैव युद्धस्य दृश्यते चतुर्णामेवहि गतिर्वानराणां तरस्विनां बालीपुत्रस्य नीलस्य मम राज्ञस्य धीमतः यावज्जानामि वैदेहीं यदि जीवति वा न वा तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजां तथा सा चिन्तयामासा मुहूर्तं कपिकुञ्जरा गृहे शृङ्गे स्थितस्तस्मिन् रामस्याभ्युदयं तथा अनेन रूपेण मया न शक्या राक्षसां पुरी प्रवेष्टुं राक्षसैर्गुप्ता क्रूरैः बलसमन्वितैः महौजसो महावीर्या बलवन्तश्च राक्षसाः वञ्चनीया मया सर्वे जानकीं परिमार्गता लक्ष्येण रूपेण रात्रौ लङ्कापुरी मया प्राप्तकालं प्रवेष्टुं मे कृत्यं साधयितुं महत् तां पुरीं तादृशीं दृष्ट्वा दुराधर्षासुरासुरैः हनुमाश्चिन्तयामास विनिश्वस्य मुहुर्मुहुः केनोपायेन पश्येयं मैथिलीयं जनकात्मजाम् अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना न विनश्येत कथं कार्यं रामस्य विदितात्मनः एकामेकस्तु पश्येयं रहिते जनकात्मजां भूताश्चार्था विनश्यन्ति देशकालविरोधिताः विक्लवं दूतमासाद्य तमासूर्योदयो यथा अर्थानर्थान्तरे बुद्धिः निश्चितापि न शोभिते घातयन्ति ये कार्याणि दूताः पण्डितमानिना न विनश्येत कथं कार्यं वैकलव्यं न कथं भवेत् लङ्घनं च समुद्रस्य कथं तु न भवेत् वृथा मयि दृष्टे तु रक्षोभिः रामस्य विदितात्मना भवेद् व्यर्थमिदं कार्यं रावणानर्थमीक्षिताः न हि शक्यं क्वचित् स्थातुमभिज्ञातेन राक्षसैः अपि राक्षसरूपेण किमुतान्येन केनचित् वायुरप्यत्र नाज्ञाताश्चरेदिति मतिर्मम नैयत्याविदितं किञ्चित् रक्षसां भीमकर्मणां याहं यदि तिष्ठामि स्वेन रूपेण संवृता विनाशमुपयास्यामि भर्तुरर्थस्य हास्यति तदहं स्वेन रूपेण रजन्यां ह्रस्वतां गता लङ्कामहीपतिष्यामि राघवस्यार्थसिद्धये रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदां
प्रविश्य भवनं सर्वं द्रक्ष्यामि जनकात्मजाम् इति निश्चित्य हनुमान् सूर्यास्तमयं कपिः आचिकाञ्चे तदा वीरो वैदेह्या दर्शनोत्सुकाः। सूर्ये चास्तं गते रात्रौ देहं संक्षिप्य मारुतिः वृषदंशकमात्रोऽथ बभूव अद्भुतदर्शनाः। प्रदोषकाले हनुमास्तूर्णमुत्पत्य वीर्यमान् प्रविवेश पुरीं रम्यां प्रविभक्ति महापताम्। प्रसादमालाविनीतां स्तम्भैः काञ्चनसन्निभैः शातिकुम्भैर्निभैः गन्धर्वनगरोपमां सप्तभौमाष्टकभौमैश्च स ददर्शा महापुरीं तलैः स्फटिकसङ्कीर्णैः कार्तस्वरविभूषितैः वैदूर्यमणिचित्रैश्च मुक्ताजालविभूषितैः तैस्तैः सशुशुभिरे तानि भवना अन्यत्र रक्षसां काञ्चनानि विचित्राणि तोरणानि च रक्षसां लङ्कामुद्योतयामाशु सर्वथा समलङ्कृताम्। काञ्चनानि विचित्राणि तोरणानि च राक्षसां लङ्कामुद्यतामासु सर्वथा समलङ्कृताम्। अचिन्त्यमद्भुताकारं दृष्ट्वा लङ्कां महाकपिः आसीद् विषण्णो हृष्टाश्च वैदेह्या दर्शनोत्सुकाः। सा पाण्डुरावेद्य विमानमालिनीं महार्यजाम्बोनदजालतोरणं यशस्विनीं रावणबाहुपालितां चपाश्चरे भीमबलैः सुपालिताम्। चन्द्रोऽपि साचिव्यमिवास्य पूर्वं तारागणैः मध्ये गतो विराजितं ज्योतिष्नावितानेन वितत्य लोकानुतिष्ठतेनेकसहस्ररश्मिः शङ्खप्रभं क्षीरमृडालवर्णा मुद्गच्छमानं व्यभासमानं ददर्श चन्द्रं सकपिप्रवीरा पौलीयमानं ससरसीव हंसम्। तृतीय सर्गः सालम्बशिखरे लम्बे लम्बतो यत् सन्निभे सत्त्वमास्थाय मेधावी हनुमान् कपिकुञ्जरा निशीलङ्कां महासत्तो विवेशा कपिकुञ्जरा रम्यकानन्तो याढ्यं पुनीं रावणपालितां शरदाम्बोदरप्रख्यै भवनैरूपशोभितां सागरोपनिर्घोषां सागरनलसेवितां सुपुष्टबलसम्पुष्टां यक्षैर्विटपपावितीं चारुतोरणनिर्यूहां पाण्डुद्वारतोरणाम्। भुजगाचरितां गुप्तां शुभ्रां भोगवतीमिवा तासविद्युद्घनाकिरणा ज्योतिर्गणनिसेवितां चण्डमारुतनिर्यादं यथा चाप्यमरावतीं शातकुम्भेन महता प्राकारेणाभिसंवृतां किङ्किणीजालघोषाभिपताकाभिरलङ्कृताम् आसाद्य सहसा हृष्टा प्रकारामभिवेदितवान् विस्मयाविष्टहृदया पुरीमालोक्य सर्वतः जाम्बूनदमयैः द्वारैः वैदूर्यकृतवेदिकैः वज्रस्फटिकमुक्ताभिः मणिकुट्टिमभूषितैः तप्तहाटकनिर्यूहैः राजतामलपाण्डुरैः वैदूर्यकृतसोपानैः स्फटिकान्तपांशुभिः चारुसंजवनोपेतैः खमिवोत्पतितैः शुभैः कौञ्चबर्हणसङ्घुष्टैः राजहंसनिसेविते तुर्याभरणनिर्घोषैः सर्वथा परिनादितां वस्त्रोकरसारप्रतिमां समीक्ष्य नगरीं तथा
खमिवोत्पतितं लङ्कां जहर्षं हनुमान् कपि तां समीक्ष्य पुरीं लङ्कां राक्षसाधिपते शुभाम् अनुत्तमा वृद्धिमतीं विचिन्त्यामास वीर्यवान् नेमन्येन नगरी शक्यं दर्शितुं बलात् रक्षिता रावणबलैरुध्यता युधपरिपाणिभिः कुमुदाङ्गयोर्वापि सुसेनस्य महाकपे प्रसिद्धेयं भवेद्भूमे मैन्द्रदुविधयोरपि विवस्वततनूजस्य हरेस्य कुशपर्वणा ऋषक्षकपिमुख्यस्य मम चैव गतिर्भवेत् समीक्ष्य च महाबाहो राघवस्य पराक्रमं लक्ष्मणश्च विक्रान्तमभवत् प्रीतिमान् कपि तां रत्नवसनोपेतां गोष्ठागारावतंसिकां यन्त्रागारस्थिनीं वृद्धां प्रमदामि विभूषितां तां नष्टतिमिरां दीपै भास्वरैश्च महाग्रहैः नगरीं राक्षसेन्द्रस्य सा ददर्श महाकपि अथ सारिशार्दूलं प्रविशन्तं महाकपिं नगरी स्वेन रूपेण ददर्श पवनात्मजां सा तं हरिवरं दृष्ट्वा लङ्का रावणपालिता स्वयमेव उत्थिता तत्र विकृतानन्दर्शिनां पुरस्तात् तस्य वीरस्य वायुशूनोरतिष्ठता मुञ्चमाना महानादमब्रवीत् पवनात्मजम् कस्त्वं केन च कार्येण यः प्राप्तो वनालया कथयस्त्वत्तत्त्वं यावत् प्राणा भरन्ति ते न शक्यं खल्वयं लङ्का प्रवेष्टुं वानरत्वया रक्षिता रावणबलैरभिगुप्ता समयं समन्तता अथ तमब्रवीद् वीरो हनुमानग्रता स्थितां कथयिष्यामि तत्त्वं यन्मां त्वं परिप्रेक्ष्यसे का त्वं विरूपनयना पुरद्वारे अवतिष्ठसे किमर्थं चापि मां क्रोधान् निर्वदस्यसि दारुणि हनुमद्वचनं श्रुत्वा लङ्का सा कामरूपिणी उवाच वचनं क्रुद्धा परुषं पवनात्मजम् अहं राक्षसराजस्य रावणस्य महात्मनाम् आज्ञा प्रतीक्षा दुर्धर्षं रक्षामि नगरीमिमाम् न शक्यं ममवज्ञाय प्रवेष्टुं नगरीमिमाम् अद्य प्राणैः परित्यक्ता स्वप्यसे निहितो मया अहं हि नगरी लङ्का स्वयमेव पुलवङ्गम सर्वथा परिरक्षामि यतस्ते कथितो मया लङ्कायां वचनं श्रुत्वा हनुमान् मारुतात्मजा यत्नवान् सा हरिश्रेष्ठा स्थिता शैले वा परा सा त्वां स्त्रीरूपविकृतं द्वारं वानरपुङ्गवा आबभासे यत् मेधावी सत्त्वान् पल्लवगर्षभा द्रक्ष्यामि नगरीं लङ्कां साट्प्राकायतोरणाम् इत्यर्थमे सम्प्राप्ता परं कौतूहलं हि मे वनान्युपवनानिह लङ्काया काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनं हि मे तस्य तद्वचनं श्रुत्वा लङ्का सा कामरूपिणी भूय पुनर्वाक्यं बभासे परुषाक्षरं मां निर्जित्य दुर्बुद्धे राक्षसेश्वरपालितां न शक्यं हृदय मे द्रष्टुं पुरीयं वानराधम तथा सा हरिशार्दूलस्मवाच निशाचरीं दृष्ट्वा पुरीविशां भद्रे पुनर्यास्ये यथा गतं तथा कृत्वा महानादं सा वै लङ्का भयङ्करं तलेन वानरश्रेष्ठं ताडयामास वेगितं तथा सा हरिशार्दूलो लङ्कया ताडितो भृशं ननाद सुमहानादं वीर्यवान् मारुतात्मजा तथा संवर्तयामासा वामहस्तस्य स्वङ्गुली मुष्टिनाभिजघानयनां हनुमान् क्रोधमूर्छिताम् स्त्रीचेति मन्यमानेन नातिक्रोधा स्वयं कृता सा तु तेन प्रहारेण बेहलाङ्गी निशाचरी पपात सहसा भूमौ विकृतानन्दर्शना
ततस्तु हनुमान् वीरस्तां दृष्ट्वा विनिपातिताम् कृपां चकार तेजस्वी मन्यमाना स्त्रियं च ताम् ततो वै वृषमुद्विग्ना लङ्का सा गद्गदाक्षरम् उवाचा गर्वितं वाक्यं हनुमन्तं प्लवङ्गमाम् प्रसीद सुमहाबाहो त्रायस्व हरिषत्तमां समये सौम्य तिष्ठन्ति सत्त्वन्तो महाबला अहं तु नगरी लङ्का स्वयमेव प्लवङ्गमा निर्जिताहं त्वया वीर विक्रमेण महाबल इदं च तथ्यं शृणु मे ब्रुवन्त्या वै हरीश्वरा स्वयं भवा दत्तं वरदानं यथा मम यदा त्वं वानरा कश्चिद् विक्रमाद्वसमानये तदा त्वं हि विज्ञेयं राक्षसां भयमागतं सा हि मे समया सौम्य प्राप्तो अद्य तव दर्शनात् स्वयंभूभीता सत्यो न तस्यास्ति न व्यतिक्रमः सीता निमित्तं राज्ञास्तु रावणस्य दुरात्मनः राक्षसां चैव सर्वेषां विनाशः समुपागतः तत्प्रविश्य हरिश्रेष्ठा पुरीं रावणपालितां विधत्सौ सर्वकार्याणि यानि ह्यवाञ्छसि प्रविश्य शापोपहतां हरीश्वरा पुरीं शुशुभां राक्षसमुख्यपालिताम् यदृक्षया त्वं जनकात्मजां सतीं विमागं सर्वत्र गतो यथा सुखम् इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे तृतीय सर्गः। सा निर्जित्य पुरीं लङ्कां श्रेष्ठां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमा अद्वारेण महावीर्या प्राकारामवपुप्लुवे निशीलङ्कां महासत्तो विवेशा कपिकुञ्जरा प्रविश्य नगरीं लङ्कां कपिराजहितङ्करः चक्रे यत्पादं शव्यं च सत्पुराणां सातुमूर्धनि प्रविष्टा सत्त्वसम्पन्नो निशायां मारुतात्मजा सा महापथमास्थाय मुक्तपुष्पविराजितं ततस्तु तां पुरीं लङ्कां रम्यामाभिययौ कपि हसितो कृष्टनिनदैः तुर्यघोषपुरस्कृतैः वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः गृहमेधैः पुरी रम्या भवासेध्योरिवाम्बुदैः प्रज्वाल तदालङ्कारक्षोगणगृहेषु वै सिताभ्रसदृशैः चित्रैः पद्मस्वस्तिकसंसितैः वर्धमानगृहेश्चापि सर्वथा सुविभूषितैः तां चित्रमाल्याधरणां कपिराजहितं कर राघवार्ते चरण श्रीमान् ददर्श च ननन्द च भवनाद् भवनं गच्छन् ददर्शा कपिकुञ्जरा विविधाकृतरूपाणि भवनानि ततस्तता शुश्राव्यरुचिरं गीतं त्रिस्थानस्वरभूषितं स्त्रीणां मदनविद्धानां दिवीं चाप्सरामिव शुश्रावकाञ्चीनिनदं सुन्दपुराणां च निस्वनम् दक्षिणद्वारसहितं वर्धमानं धनप्रदं प्राग्द्वाररहितं स्वस्तिख्यं पुत्रधनप्रदं चतुर्शालं चतुर्द्वारं सर्वतो भद्रसङ्गीतं पश्चिमद्वाररहितं नद्या वर्तारयन्तु तत्र सोपाननादश्चापि भुवनेषु महात्मनाम् आस्फोटितनिनादश्च श्वेडिताश्च ततस्ततः शुश्रावजपतां तत्र मन्त्रान् रक्षो गृहेषु वै स्वाध्यायनिरतश्चैव यातु धानान् ददर्श सा रावणस्तव संयुक्तान् गर्जितो राक्षसानपि राजमार्गं समावृत्य स्थितं रक्षो गणं महत् ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून्
दीक्षितास् जटिलान् मुण्डान् गोजिनाम्बरवास दर्भमुष्टिप्रहरणा अग्निकुण्डायुधास्तथा कूटमुद्गरपाणिश्च दण्डायुर्धरानपि एकाक्षानेकवर्णाश्च लम्बोदरपयोधरान् करालान् भुवनवक्त्राश्च विकटान् वामनस्तथा धन्विना खड्गनिश्चैव शतग्निमूसलायुधान् परिघोषहस्ताश्च विचित्रकवचोज्ज्वलान् नातिस्थूलान् नातिकृशान् नातिदीर्घातिहृष्युकान् नातिघोरान् नातिकृष्णान् नातिकुब्जान् वामनान् विरूपान् बहुरूपाश्च सुरूपाश्च सुवर्चसा ध्वजिना पताकिनश्चैव ददर्शा विविधायुधान् शक्तिवृक्षायुधाश्चैव पट्टिसा निधारिणः क्षेपणीपाशहस्ताश्च ददर्शा सा महाकपि स्नग्वर्णास्त्वनुलिप्ताश्च वराभरणभूषितान् नानावेशसमायुक्तान् यथा स्वैचरान् बहून् तीक्ष्णशूलधराश्चैव वज्रिणश्च महाबलान् शतसाहस्रमव्यग्रमक्षरक्षमध्वं कपि रक्षोऽधिपतिनिर्दिष्टं ददंसन्ति पुराग्रता सा तदा तद्गृहं दृष्ट्वा माहाटकतोरणा राक्षसेन्द्रस्य विख्यातमद्रिमूर्ध्नि प्रतिष्ठितं पुण्डरीकावतंसाभिः परिखाभिः समावृतं प्रकारावृतमत्यन्तं ददर्शा स महाकपिं त्रिविष्टपनिभं दिव्यं दिव्यनादविनादितम्। वाजीरेषुतसङ्गुष्टं नादितं भूषणैस्तथा रथैर्यानविमानश्च तथा गजैः शुभैः वारणैश्च चतुर्दन्तैः श्वेताभरणिचयोपमैः भूषितैरुचिरद्वारं मत्तैश्च मृगपक्षिभिः रक्षितं सुमहावीर्ये यातुधानैः सहस्रशा राक्षसाधिपते गुप्ता मा विवेशागृहं कपि साहेमजाम्बूनदचक्रवालं महार्यमुक्तामणिभूषितान्तं परार्धकाला गुरुचन्दनार्या सरावणन्ता पूर्मा विवेश। इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 4th सर्गः।